आद्यस्य नः कुलपतेर्भूताभिरामं श्रीमत्तदङ्घ्रियुगलं प्रणमामि मूर्ध्ना भूतं सरश्च महदाह्वयभट्टनाथ श्रीभक्तिसान्द्रशेखरयोगिवाहान् भक्ताङ्घ्रिपरकालयतीन्द्रविश्रान् श्रीमत्पराङ्कुशमुनिं प्रणतोऽस्मि नित्यम् श्रियः पदेः निखिलहेय प्रत्यनीककल्याणैकतानस्य श्वेतरसमस्तवस्तुविलक्षणज्ञानानन्दैकस्वरूपस्य स्वाभाविकानवधिकातिशयज्ञानबलैश्वर्यशक्तेजः प्रवृत्त्यसङ्ख्येय कल्याणगुणगणमहोददेः श्रीवैकुण्ठनिलयस्य श्रीभूनीडानायकस्य परात्परस्य परब्रह्मणो भगवतो नारायणस्य चरणारविन्दयोः साष्टाङ्गदण्डवत् प्रणुतिं विनिवेदयामि। अत्र समुपस्थितान् सर्वान् नमस्करोमि। स्वामी रामानुज संस्कृताध्ययन केन्द्रेण वाक्कौशलम् अभिवर्धयितुं प्रत्यमावस्यं सभेयं समायोज्यते। तदनुगुणमेव अमावस्यान्तरूपेण आषाढमासे पूर्णिमान्तरूपेण श्रावणे मासे कृष्णे पक्षे अमावस्यायाम् अद्य षष्ठतमशृङ्खलागत द्वितीयभागलक्षण वाग्वर्धिनी सभा समायोज्यते। अस्यां हि भवतां भवतीनां च समेषां हार्दिकं स्वागतं व्याहरामि। कार्यक्रमस्यास्य अध्यक्षबिरुदमलङ्कर्तुं श्री विश्वनाथनगरीभूत वाराणसी स्थितस्य श्री सन्यासी संस्कृतमहाविद्यालयस्य व्याकरणविभागाध्यक्षाः श्रीमन्तः डॉक्टर गोविन्दपौडेल महोदयाः विनिवेद्यन्ते यत्ते जनस्यास्य विज्ञापनमुदरीकृत्य अध्यक्षबिरुदमलङ्कुर्वन्तु इति। कार्यक्रमं वाक्यार्थं चालयन्तु। प्रारभामहे वयम्। अद्य सम्प्रति प्रथमः प्रवक्ता श्री ध्रुवरामानुजदासमहोदयः तं प्रति विनिवेदयामि स्वीयं विषयं प्रस्तौतु इति। ततश्च अग्रिमः प्रवक्ता भविष्यति श्री बिपिनमिश्रमहोदयः, कृपया सज्जीभूय वर्तताम् इति। अडियन् एवं प्रार्थना अस्ति, इत्युक्ते द्वितीयावसरः दीयते चेत् सौकर्यं, यतोहि इदानीं किं कालान्तरात् आयन् अस्मि। तर्हि विपिनमहोदयाः सज्जीभूताः किं सम्प्रति? आं महोदय, नमस्कारः। प्रारभ्यताम्। लक्ष्मीनाथसमारम्भां नाथया मुनिमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। सर्वादौ अस्याः संगोष्ठ्याः अध्यक्षवर्यान् च प्रणम्य अथ च संयोजकमहोदयान् च धन्यवादं विधाय इदानीं साक्षात् स्ववाक्यार्थः प्रस्तौमि। चलचित्रः तत् कर्तुं शक्यते किम्? तर्हि अष्टाध्याय्यां भगवता पाणिनिना तृतीया विभक्तिविधायकं सूत्रमारब्धं यत् कर्तिकरणयोः तृतीया इति। तर्हि कर्तरि करणे चार्थे तृतीया विभक्तिः भवति। तर्हि जिज्ञासा भवति यत् कस्तावत् कर्तिपदार्थः इति जिज्ञासायां भगवता पाणिनिना अपरं सूत्रं विरचितं यत् स्वतन्त्रः कर्ता इति। तर्हि किं नाम स्वतन्त्रम् इति जिज्ञासायाम् आचार्यैः जयदेवमिश्रैः एतस्मिन् विषये केचन विचाराः उपस्थाप्यन्ते। तर्हि ते उच्यन्ते यत् व्यापाराश्रयत्वं स्वतन्त्रं, नाम व्यापाराश्रयस्य कर्तृसंज्ञा भवति अनेन सूत्रेण। तर्हि देवदत्तः पचति इत्यत्र विक्लिप्तनुकूलव्यापारः प्रतिभात्वर्थः, तदा देवदत्तः अथवा तस्य कर्तृसंज्ञा सिद्धा। किन्तु यदि व्यापाराश्रयत्वं स्वातन्त्र्यम् इति उच्यते चेत् तर्हि सर्वेषामपि कारकाणां कर्तृत्वापत्तिः। यतोहि सर्वेषामपि कारकाणां यत्किञ्चित् व्यापारद्वारेणैव प्रधानीभूता या पाकक्रिया तस्याः क्रियायाः स्वास्वव्यापारद्वारेणैव प्रधानक्रियानिष्पादकत्वं तत्तत्कारकेषु वर्तते। अतः यदि व्यापाराश्रयत्वं स्वातन्त्र्यम् इति अङ्गीक्रियते चेत् सर्वेषामपि कारकाणां कर्तृत्वापत्तिः। अतः व्यापाराश्रयत्वं व्यापारनिष्पादकत्वं च समानम् इति मत्वा निष्पादकत्वं व्यापाराश्रयत्वं
तर्हि एवं लक्षणं स्वीकर्तुं न शक्यते, यतोहि सर्वेषामपि कारकाणां कर्तृत्वापत्तिः दोषः वर्तते। अतः इदानीं तद्दोषवारणाय इदानीं व्यापारे धात्वर्थः इति पदं इति विशेषणं निवेश्यते। तेन धात्वर्थ व्यापारास्य त्वं स्वातन्त्र्यं यदि एवं लक्षणं क्रियते चेत् सर्वेषामपि करणादिकारकाणां न कर्तृत्वापत्तिः। कथं? यतोहि देवदत्तः स्थाल्यां काष्ठैः ओदनं पचति इत्यत्र प्रधानीभूताया विक्लिप्त्यनुकूलपाकक्रिया नाम प्रधानीभूताया पाकानुकूलक्रिया सा क्रिया काष्ठादिनिष्ठ यः ज्वलनव्यापारः तं व्यापारं विना न सम्भवति। अथ च स्थालिनिष्ठ यः ओदनसमावेशनव्यापारः सव्यापारमन्तरा प्रधानीभूताया पाकक्रिया स भवितुमेव नार्हति। अतः यदि धात्वर्थव्यापारास्यत्वं यदि एवम् उच्यते चेत् तर्हि देवदत्तः स्थाल्यां काष्ठैः ओदनं पचति इत्यत्र प्रधानीभूताया पाकक्रिया सा धात्वर्थ एव, अतः तदाश्रयः देवदत्तः, अतः तस्य कर्तृसंज्ञा भविष्यति। तर्हि इत्यत्र किञ्च यदा करणादिव्यापारस्य करणादिनिष्ठव्यापारस्य यदा धात्वर्थत्वेन विवक्षा क्रियते तदा तु तस्य कर्तृत्वं भवत्येव। यथा अस्माभिः उदाहरणमपि दृश्यन्ते, यथा असिना छिनत्ति इत्यत्र असिना इत्यत्र करणे प्रतीया वर्तते। अतः यदा असिनिष्ठः यः व्यापारः छेदनव्यापारः तद्व्यापारस्य यदा छिन्धात्वर्थत्वेन विवक्षा क्रियते तदा तु तस्य कर्तृत्वं भवत्येव। तदा प्रयोगोऽपि भवति यत् असिच्छिनत्ति इति। अतः यदा तत्तद् करणादिनिष्ठव्यापारस्य धात्वर्थत्वेन विवक्षा क्रियते तदा तु तत्तत् कारकाणां कर्तृत्वम् अस्माभिः इष्यते एव। अतः अनेन लक्षणेन किमपि व्यावर्त्यमेव नास्ति। किञ्च अनेन लक्षणं स्वीक्रियमाणे सति अग्नेः मालवकं वारयति माता इत्यत्र मालवकस्य कर्तृत्वापत्तिः। कथमिति चेत् तथा उपपाद्यते यत् इदानीं लक्षणं किं कृतं यत् धात्वर्थव्यापारास्यत्वं स्वातन्त्र्यम् इत्युक्ते कर्तृत्वमेव। अतः यदि इदानीं अग्नेः मालवकं वारयति इत्यत्र धातुः वर्तते वारिधातुः, तस्यार्थः संयोगानुकूलव्यापारः भावानुकूलव्यापारः। इदानीं धात्वर्थे व्यापारद्वयं निविष्टं वर्तते। तर्हि लक्षणघटकेन व्यापारपदेन अस्माभिः इदानीं संयोगानुकूलव्यापारः गृह्यते। तदाश्रयः माणवकः, अतः तदाश्रयत्वात् तस्यापि कर्तृत्वापत्तिः। अतः धात्वर्थव्यापारास्यत्वं स्वातन्त्र्यम् इत्यपि वक्तुं न शक्यते, यतोहि माणवकस्यापि कर्तृत्वापत्तिः। तर्हि इदानीम् आचार्यैः धात्वर्थे प्रधानीभूतम् इति पदं निवेश्यते। तर्हि इति लक्षणं स्वीक्रियमाणे सति मालवकस्य न कर्तृत्वापत्तिः। कथमिति चेत् तदा उपाद्यते यत् अग्नेः मालवकं वारयति इत्यत्र धातुः वर्तते वारिधातुः, तस्यार्थः संयोगानुकूलव्यापारः भावानुकूलव्यापारः। द्वितीयव्यापारः प्रधानीभूतव्यापारः, तदाश्रयः न मालवकः वर्तते। अतः प्रधानीभूतधात्वर्थव्यापाराभावात् मालवकस्य न कर्तृत्वापत्तिः। तर्हि प्रधानीभूतधात्वर्थव्यापारास्यत्वं स्वातन्त्र्यम् अनेन लक्षणेन मालवकस्य कर्तृत्वापत्तिः। तर्हि लक्षणमिदं स्वीक्रियमाणे सत्यपि कुत्र दोषः? यदि कर्मप्रत्ययस्थले दोषः। कथं? यतोहि देवदत्तेन ओदनः पच्यते इत्यत्र देवदत्तस्य कर्तृत्वानापत्तिदोषः। किञ्च अजा ग्रामं नीयते इत्यत्र अजायाः कर्तृत्वापत्तिः, नाम एकत्र अतिव्याप्तिः एकत्र अव्याप्तिः। अतः दोषस्य सत्त्वात् इदमपि लक्षणं स्वीकर्तुं न शक्यते। तदा दोषः कथं तद् उपाद्यते इदानीं? यतोहि देवदत्तेन ओदनः पच्यते इत्यत्र प्रधानीभूतधात्वर्थः कः?
फलमेव, यतोहि कर्मप्रत्ययसमभिव्याहे तु फलस्य प्राधान्यं भवति। अतः प्रधानीभूतधात्वर्थः कः? फलम्। तर्हि प्रधानी व्यापारः नास्ति, अतः प्रधानीभूतधात्वर्थ व्यापारास्यत्वाभावात् देवदत्तस्य कर्तृत्वानापत्तिः। किञ्च अजाग्रामं नीयते इत्यत्र निधातुः वर्तते, निधातुः तदा तस्यार्थः संयोगानुकूलव्यापारानुकूलव्यापारः। इदानीं लक्षणघटकेन प्रथमव्यापारः क्रियते, तर्हि संयोगानुकूलव्यापारः फलरूपेण इदानीं वर्तते, यतोहि कर्मप्रत्ययसमभिव्याहारे फलस्य प्राधान्यं भवति इति कृत्वा संयोगानुकूलव्यापारः अजा एव वर्तते। अतः धात्वर्थः यः प्रधानीभूतधात्वर्थः संयोगानुकूलव्यापारः तदाश्रयः अजा वर्तते, अतः तदाश्रयत्वात् तस्य कर्तृत्वापत्तिः यन्नेष्टम्। अतः उभयत्रापि दोषः वर्तते। उक्तपत्तिवारणाय इदानीम् आचार्यैः किं क्रियते यत् प्रधानीभूतधात्वर्थव्यापारे कर्तृप्रत्ययसमभिव्याहार इति विशेषणं निवेश्यते, तेन कुत्रापि दोषः न भवति। यतोहि देवदत्तेन ओदनः पच्यते इत्यत्र कर्तृप्रत्ययसमभिव्याहारे, नाम देवदत्तः ओदनं पचति इत्यत्र कर्तृप्रत्ययसमभिव्याहारे प्रधानीभूतधात्वर्थः व्यापारः तदाश्रयः देवदत्तः वर्तते, अतः तदाश्रयत्वात् तस्य कर्तृसंज्ञा सिद्धा। तदवत् अस्मिन् पक्षे उपलक्षणत्वम् अङ्गीकृत्य, यतोहि कर्तृप्रत्ययसमभिव्याहारे तु प्रधानीभूतधात्वर्थव्यापारः तदाश्रयः देवदत्तः तस्य कर्तृसंज्ञा सिद्धा। तदवत् अत्रापि एकत्र यस्य प्राधान्यं दृष्टं तस्य कर्मप्रत्ययस्थलेपि, कर्मप्रत्ययस्थले नाम देवदत्तेन ओदनः पच्यते इत्यत्र प्रधानीभूतधात्वर्थः व्यापारः नास्ति, तथापि एकत्र प्राधान्यं यस्य दृष्टं तदाश्रयस्य देवदत्तस्य कर्तृसंज्ञा सिद्धा। तद्वत् अत्रापि कर्मप्रत्ययस्थले देवदत्तः प्रधानीभूतधात्वर्थः व्यापारः नास्ति, तथापि तदाश्रयस्य देवदत्तस्य कर्तृसंज्ञा एव भवति। किञ्च अजाग्रामं नीयते इत्यत्र धातुः वर्तते संयोगानुकूलव्यापारानुकूलव्यापारः, तर्हि कर्तृप्रत्ययसमभिव्याहारे नाम अजां ग्रामं नयति इत्यत्र कर्तृप्रत्ययसमभिव्याहारे संयोगानुकूलव्यापारानुकूलव्यापारस्य प्राधान्यात् संयोगानुकूलव्यापारानुकूलव्यापारः प्रधानीभूतव्यापारः तदाश्रयः अजा वर्तते। अतः एकत्र यस्य अप्राधान्यं वर्तते तदवत् यथा अजायाः कर्तृसंज्ञा न भवति कर्तृप्रत्ययसमभिव्याहारे, तदवत् अत्रापि अजाग्रामं नीयते इत्यत्रापि संयोगानुकूलव्यापारस्य प्राधान्यस्य सत्त्वेपि तदाश्रयस्य कर्तृसंज्ञा न भवति, यतोहि उपलक्षणत्वं नाम सुबोधकत्वे सति स्वीतरबोधकत्वम् एकत्र तु प्राधान्यम् अवश्यमेव द्रष्टव्यम्। अतः अजायाः तु व्यापारः संयोगानुकूलव्यापारः स कर्तृप्रत्ययसमभिव्याहारे प्रधानीभूतः नास्ति, अतः कर्मप्रत्ययसमभिव्याहारे तदाश्रयस्य अजायाः कर्तृत्वापत्तिः नास्ति। तर्हि कर्तृप्रत्ययसमभिव्याहारे प्रधानीभूतधात्वर्थव्यापारास्यत्वं स्वातन्त्र्यम् इति लक्षणम् अस्माभिः अङ्गीकर्तुं शक्यते। तथापि यदि एवं लक्षणम् अङ्गीक्रियते तदा तु लक्षणेऽस्मिन् आत्माश्रयः वर्तते, यतोहि स्वातन्त्र्यं नाम कर्तृत्वमेव, तर्हि कर्तृत्वलक्षणे कर्तृत्वस्य प्रवेशः एव वर्तते। यथा द्रव्यस्य लक्षणं क्रियते तदा द्रव्यस्य प्रवेशेन किं भवति? आत्माश्रयः भवति। अतः तदवदत्रापि स्वातन्त्र्यलक्षणे स्वातन्त्र्यस्य प्रवेशात् किम् आत्माश्रयः दोषः जातः। कथं? कर्तृप्रत्ययसमभिव्याहारे इत्यत्र घटकीभूतं यत् कर्तृपदं विद्यते सः स्वातन्त्र्यलक्षणे एव प्रवेशो वर्तते। अतः स्वातन्त्र्यलक्षणे स्वातन्त्र्यस्य प्रवेशात् आत्माश्रयः समागतः। तदा एका उक्तापत्तिवारणा इदानीं लक्षणघटकं यत् कर्तृपदं विद्यते तस्य व्याख्यानं क्रियते। तदा उच्यते यत् लक्षणघटकं यत् कर्तृपदं विद्यते स न स्वातन्त्र्यं, यतोहि उच्यते कर्तृपदवत्वमेव संकेतसम्बन्धेन पाणिनिसंकेतसम्बन्धेन कर्तृपदवत्वमेव कर्तृत्वं तन्न स्वातन्त्र्यम्। अतः यस्य कृते अस्माभिः कर्तृत्वम् इति व्यवह्रियते तदेव लक्षणघटकं कर्तृपदं विद्यते, अतः न स्वातन्त्र्यम्। अनयोर्मध्ये आत्माश्रयः नास्ति। पुनश्च तदाचार्यैः उच्यते यत् यदि एवं क्रियते चेत् तदा तु अन्योन्याश्रयः एव। कथं? यतोहि कर्तृपदवत्वज्ञानं कथं भवति?
यदा स्वातन्त्र्यस्य ज्ञानं भवति। स्वातन्त्र्यज्ञानं कथं भवति? यदा कर्तृपदवत्वस्य ज्ञानं भवति। अतः कर्तृपदवत्वज्ञानं स्वातन्त्र्यज्ञानाधीनं, स्वातन्त्र्यज्ञानं कर्तृपदवत्वज्ञानाधीनम्। अतः अनयोर्मध्ये अन्योन्याश्रयः समागतः। तर्हि उक्तापत्तिवारणाय इदानीम् आचार्यैः कर्तृप्रत्ययसंहिव्याहारे इत्यस्थाने तिप्रत्ययसंहिव्याहारे इति निवेश्यते। तदा आचार्यैः उच्यते यत् तिप्रत्ययसंहिव्याहारे प्रधानीभूत धात्वर्थव्यापारस्य त्वं स्वातन्त्र्यम्। अनेन लक्षणेन किं जातं? यतोहि यदा कर्तृत्वस्य प्रवेशः आसीत् तदा तु आत्माश्रयः आसीत्। अतः आत्माश्रयः तिप्रत्ययसंहिव्याहारे निवेशेन तदा आत्माश्रयः नास्ति। किञ्च यदा आत्माश्रयः आसीत् तदा अन्योन्याश्रयोऽपि आगतमासीत्, अतः तदपि नास्ति। तर्हि दोषत्रयमपि गतं। तथापि कर्मप्रत्ययस्थले यदा कर्तृप्रत्ययसंहिव्याहारे नाम पूर्वस्मिन् लक्षणे एव दोषः ददाति कि यदा कर्तृप्रत्ययसंहिव्याहारे तस्य विशेषणत्वम् अङ्गीक्रियते। नाम विशेषणत्वं नाम इतरव्यावर्तकत्वमेव विशेषणत्वं भवति खलु। तर्हि विशेषणत्वपक्षे तु यदा कर्मप्रत्ययसंहिव्याहारे कर्तृप्रत्ययसंहिव्याहारो न भवति तदा तु विशेषणत्वपक्षे तु दोषः अस्त्येव। अतः तिप्रत्ययसंहिव्याहारे इति दीयते। एतत् लक्षणं स्वीक्रियमाणे सत्यपि एधते देवदत्तः इत्यत्र दोषः। यतोहि एधते इत्यत्र तङ् प्रत्ययसंहिव्याहारः न चिप् प्रत्ययसंहिव्याहारः। अतः चिप् प्रत्ययसंहिव्याहाराभावात् तस्य देवदत्तस्य कर्तृसंज्ञा अनापत्तिः। पुनश्च कर्मप्रत्ययस्थले तु दोषः अस्त्येव। तदा इदानीं द्वयोर्मध्ये इदानीम् चिप् प्रत्ययसंहिव्याहारो भवति, प्रत्ययसंहिव्याहारो वा भवति, एकत्र तु दोषः अस्त्येव। अतः समेषामपि दोषाणां निवारणाय इदानीम् आचार्यैः किञ्चित् लक्षणं परिस्क्रियते। तथा नूतनं लक्षणं यत् प्रधानीभूत धात्वर्थाश्रयत्वमेव स्वातन्त्र्यम्। किन्तु इदानीं प्राधान्यं कीदृशं ग्राह्यं तद् विव्रियते। यतोहि शाब्दबहुधीय विशेषता न इदानीं गृह्यते। तर्हि प्राधान्यं च जनकत्वेन प्रतीयमानत्वं न तु शाब्दबहुधीय विशेषताश्रयत्वम्। तर्हि अनेन लक्षणेन किं जातं? देवदत्तेन ओदनः पच्यते इत्यत्र किमस्ति? देवदत्तेन ओदनः पच्यते इत्यत्र धातुः वर्तते, पच् धातुः। तस्यार्थः विपरीतनुकूलव्यापारः। सव्यापारः शाब्द तस्मिन् व्यापारे शाब्दबोधीय प्राधान्यं नास्ति। तथापि संयोगरूपफलजनकत्वेन प्रतीयमानत्वं विद्यते तस्मिन् व्यापारे। अतः जनकत्वेन प्रतीयमानत्वस्य प्राधान्यस्य सत्त्वात् तदाश्रयस्य देवदत्तस्य कर्तृत्वं सिद्धम्। पुनश्च एवं लक्षणे स्वीक्रियमाणे सत्यपि आचार्यैः अग्रे दोषः ददाति। प्रधानीभूत धात्वर्थाश्रयत्वं स्वातन्त्र्यं, प्राधान्यं च जनकत्वेन प्रतीयमानत्वं न तु शाब्दबोधीय विशेषताश्रयत्वं। तर्हि व्यापाराश्रयः कः? अजा वर्तते। यतोहि संयोगः कः क्रियते? अजा एव क्रियते। अतः संयोगानुकूलव्यापाराश्रयः अजा वर्तते। तस्मिन् अजानिष्ठः यः व्यापारः स व्यापारः संयोगरूपफलजनकत्वेनैव प्रतीयमानत्वम्। अतः प्राधान्यस्य नाम संयोगरूपफलजनकत्वस्य प्राधान्यस्य सत्त्वात् तस्मिन् व्यापारे प्राधान्यमागतम्। अतः तदाश्रयस्य अजायाः कर्तृत्वापत्तिः। तर्हि उक्तापत्तिवारणाय इदानीं पुनः लक्षणस्यैव परिष्करणं क्रियते यत् जनकत्वेन प्रतीयमानत्वम् इत्यस्य भावः वर्तते यत् जनकत्वेन अप्रतीयमानत्वम्। तर्हि अजानिष्ठः यः व्यापारः संयोगानुकूलव्यापारः स व्यापारः जन्यत्वेन प्रतीयमानत्वस्य सत्त्वेपि द्वितीयव्यापारेण जन्यमेव वर्तते। नाम संयोगानुकूलव्यापारेण जन्यः अजानिष्ठः व्यापारः। अतः प्राधान्यं नास्ति तस्मिन् व्यापारे, प्राधान्यं नास्ति। अतः प्रधानीभूतव्यापाराश्रयत्वाभावात् अजायाः न कर्तृत्वापत्तिः। तर्हि इदानीम् उक्तापत्तिवारणाय पुनः आचार्यैः अग्रे क्रियते यत् यदि एवम् उच्यते तदा तु ऋयन्तस्थले दोषः। कथं?
हि प्रयोज्य कर्तृसंज्ञा न भविष्यति। यतोहि देवदत्तेन यज्ञदत्तः पाचयति इत्यत्र देवदत्तः यः प्रयोज्यकर्ता तद्निष्ठा या व्यापारः स व्यापारः प्रयोजकनिष्ठव्यापारेणैव जन्यः। अतः यदि प्राधान्यं यदि जनकत्वेन प्रतीयमानत्वम् अथ च जन्यत्वेन अप्रतीयमानत्वं गृह्यते चेत् प्रयोज्यनिष्ठा यः व्यापारः स व्यापारः प्रयोजकनिष्ठव्यापारेण जन्यमेव अस्ति। अतः तदाश्रयस्य देवदत्तस्य कर्तृत्वानापत्तिः। तदा उच्यते आचार्यैः यत् अत्र दोषः तु अस्त्येव, तदा उक्तापत्तिवारणा इदानीं पुनः लक्षणान्तरं क्रियते। तर्हि आचार्यैः उच्यते यत् स्वविशिष्टव्यापारस्य त्वं स्वातन्त्र्यं नाम स्वपदेन धातुः ग्रहणं नाम धातुविशिष्टव्यापारस्य त्वं स्वातन्त्र्यं। तर्हि धात्वर्थव्यापारे वैशिष्ट्यं च स्वजन्यबोधविषयत्वेन तात्पर्यविषयत्वं स्वजन्यबोधविषयत्वेन तात्पर्यविषयीभूतार्थनिरूपित जन्यत्वेन प्रतीयमानत्वम् एतत् उभयसम्बन्धेन धातुविशिष्टव्यापारस्य त्वं कर्तृत्वम्। तदा इदानीं संघट्यते यत् देवदत्तः यज्ञदत्तेन पाचयति इत्यत्र धातुः वर्तते पाचि धातुः। पाचि धातोः प्रकृतिभूता धातुः पच् धातुः। तर्हि इदानीं धातुः वर्तते स्वपदेन इदानीं धातुः गृह्णं। तर्हि स्वं धातुः स्वं पच् धातुः लिट् प्रकृतिभूत पच् धातुः तज्जन्यः बोधः विक्लिप्तनुकूलव्यापार विषयकबोधः तज्जन्यबोधविषयत्वेन तात्पर्यविषयत्वं व्यापारे अस्ति। अतः प्रथमः सम्बन्धः गतः। इदानीं द्वितीयः सम्बन्धः कः? तर्हि स्वं ऋच् प्रकृतिभूत पच् धातुः तज्जन्यः बोधः विक्लिप्तनुकूलव्यापारः। तर्हि तद्व्यापार स्वजन्यबोध तर्हि विक्लिप्तनुकूलव्यापार इदानीं स्वं पच् धातुः तज्जन्यः बोधः विक्लिप्तनुकूलव्यापारजन्यः बोधः तज्जन्यबोधविषयत्वेन तात्पर्यविषयत्वं संयोगः अस्ति। अतः तन्निरूपित संयोगनिरूपित अजन्यत्वेनैव प्रतीयमानत्वं व्यापारः अस्ति। अतः पच धातु विशिष्ट व्यापारः देवदत्तव्यापारः तदाश्रयस्य देवदत्तस्य कर्तृसंज्ञा सिद्धा। इदानीं प्रयोजक यः कर्ता वर्तते यज्ञदत्तः तस्मिन् संघटयामि यत् ऋयन्तधातुः पच् धातुः त्वं ऋयन्तपाचि धातुः तज्जन्यः बोधः व्यापारानुकूलव्यापारः तज्जन्यबोधविषयत्वेन तात्पर्यविषयत्वं द्वितीयव्यापारे अस्ति। पुनश्च द्वितीयः सम्बन्धः स्वं ऋयन्तपाचि धातुः तज्जन्यः बोधः विक्लिप्तनुकूलव्यापारानुकूलव्यापारः तज्जन्यबोधविषयत्वेन तात्पर्यविषयत्वं संयोगानुकूलप्रथमव्यापारः तद्व्यापः तर्हि तन्निरूपित संयोगानुकूलव्यापारनिरूपित अजन्यत्वेनैव प्रतीयमानत्वं द्वितीयव्यापारे अस्ति। अतः इदानीं द्वितीयोऽपि सम्बन्धः गतः। अतः पच धातु पाचि धातु विशिष्ट व्यापाराश्रयः यज्ञदत्तः वर्तते। अतः तदाश्रयस्य यज्ञदत्तस्य कर्तृत्वं सिद्धम्। किञ्च इदानीं यदि एवं लक्षणं स्वीक्रियमाणे सत्यपि ऋयन्तस्थले दोषः नास्ति, तथापि अग्नेः माळवकं वारयति इत्यत्र माळवकस्य पुनः कर्तृत्वापत्तिः। यतोहि इदानीं धातुः वर्तते स्वं वारि धातुः तज्जन्यः बोधः विक्लिप्तनुकूलव्यापारजन्यः बोधः तज्जन्यबोधविषयत्वेन तात्पर्यविषयत्वं प्रथमव्यापारे अस्ति। द्वितीयः सम्बन्धः स्वं वारि धातुः तज्जन्यः बोधः संयोगानुकूलव्यापारः भावानुकूलव्यापारः तज्जन्यबोधविषयत्वेन तात्पर्यविषयत्वं संयोगे। अतः तत्संयोगनिरूपित अजन्यत्वेनैव प्रतीयमानत्वं प्रथमव्यापारे अस्ति। अतः तदाश्रयस्य माळवकस्य कर्तृत्वापत्तिः। तर्हि उक्तलक्षण स्वीक्रियमाणे सत्यपि माळवकस्य पुनः कर्तृत्वापत्तिः समागता। अतः एतदपि दोषवारणा इदानीं लक्षणे तृतीयः सम्बन्धः निवेश्यते। स च स्वजन्यबोधविषयत्वेन तात्पर्यविषयीभूतार्थनिरूपित जन्यत्वेन प्रतीयमानः अभावः तत् अप्रतियोगित्वम्। एतत् सम्बन्धेन धातुविशिष्टव्यापाराश्रयत्वं कर्तृत्वं ग्राह्यम्। तच्च इदानीं संघटयामि यत् स्वं वारि धातुः तज्जन्यः बोधः विक्लिप्तनुकूलव्यापारः भावानुकूलव्यापारः तज्जन्यबोधविषयत्वेन तात्पर्यविषयीभूतार्थः द्वितीयव्यापारः
तज्जन्यत्वेन प्रतीयमानः अभावः स अभावः संयोगानुकूलव्यापारस्य प्रतियोगित्वमेव अस्ति। नाम संयोगः अभावस्य प्रतियोगी एव अस्ति। तर्हि लक्षणे किमस्ति? अप्रतियोगित्वं भवेत्। नाम संयोगः तु अभावस्य प्रतियोगी एव अस्ति। अतः तृतीयसम्बन्धस्य व्यापारे अभावात्, तृतीयसम्बन्धस्य लक्षणे अभावात् इदानीं मालवकवृत्तिः संयोगानुकूलव्यापारः। तर्हि वारिधातुविशिष्टव्यापारः न जातः, अतः तदास्य मालवकस्य न कर्तृत्वादिः। तर्हि इदानीं धातुविशिष्टव्यापारास्यत्वं स्वातन्त्र्यं वैशिष्ट्यं च सुजन्यबोधविषयत्वेन तात्पर्यविषयत्वं सुजन्यबोधविषयत्वेन तात्पर्यविषयीभूतार्थनिरूपित अजन्यत्वेन प्रतीयमानत्वं तथा च स्वजन्यबोधविषयीभूतार्थनिरूपित अजन्यत्वेन जन्यत्वेन प्रतीयमान अभाव प्रतियोगित्वम् एतत् तृतीयसम्बन्धेन धातुविशिष्टव्यापारास्यत्वं स्वातन्त्र्यम् इति लक्षणम् अस्माभिः सुस्थिरं भवति इति उक्त्वा अहं विरमामि। धन्यवादः। धन्यवादाः। इदानीं महान् सन्तोषः, अत्यन्तं सुन्दरं। कुत्र पठति? इदानीं काशी हिन्दू विश्वविद्यालये आचार्यकक्षायाम् एव। काशी। धन्यवादाः। ध्रुवमहोदयाः सज्जीभूताः किम्? अग्रिमः प्रवक्ता श्री शिवम् ओझा महोदयः सज्जीभूय वर्तते। लक्ष्मीनाथसमारम्भान् नाथयामुनमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। अस्मद्गुरुसमारम्भान् यतिशेखरमध्यमाम् लक्ष्मीवल्लभपर्यन्तां वन्दे गुरुपरम्पराम्। श्रीगुरुभ्यो नमः। सभायां विद्यमानान् सर्वान् आचार्यान् नमस्कृत्य प्रणम्य एरनेकाचो संयोगपूर्वस्य इति सूत्रमुपयुज्य यथामति किञ्चित् वक्तुम् ईहे। वस्तुतः कुमारी इति शब्दस्य कुमारीम् आत्मनः इच्छति इत्यस्मिन् अर्थे विप्रत्यये क्यच् प्रत्यये अनुबन्धादिकार्ये कृते कुमारीय इति स्थिते, तस्मात् पुनः कर्तरि क्विप् कृते कर्तृर्थे क्विप् अनुबन्धलोपे पकारः गच्छति, ककारस्य लशक्वतति इत्येवं इत्संज्ञा लोपः भवति, वकारः अवशिष्टः कुमारीया वा इति स्थितिः। इदानीं लोपो व्योर्वलि इत्येवं यकारस्य लोपो भवति, वकारस्य वेरप्रत्ययस्य इत्येवं लोपो भवति, कुमारी इति सिद्ध्यति रूपम्। अस्य कृदन्तत्वात् प्रातिपदिकसंज्ञा भवति। अयं क्विबन्ताः धातुत्वं न जहाति इत्यतः अस्य धातुत्वमपि अस्ति, प्रातिपदिकत्वमपि सम्पाद्य इदानीं सुबुत्पत्तिर्भवति। हल्ङ्यादिना शुभलोपे कुमारी इति सिद्ध्यति। इदानीम् अजादि सु औ प्रत्यये परे कुमारी औ इति स्थिते अत्र विषयः अस्ति। अचिष्णुधातुब्रवां योर्यङ्वङ्गौ इत्यनेन सूत्रेण अत्र इयङि प्राप्ते सूत्रमिदम् आरभ्यते। एरनेकाचो संयोगपूर्वस्य इति। एः अनेकाचः असंयोगपूर्वस्य इति त्रिपदमिदं सूत्रम्। एः इति ईवर्णस्य षष्ठ्यन्तं रूपम्। एकः अच् यस्मिन् सः एकाच्, न एकाच् अनेकाच्, तस्य अनेकाचः इति षष्ठ्यन्तम् इदं रूपम्। न संयोगः असंयोगः, संयोगः नास्ति संयोगः पूर्वं पूर्वः यस्य सः असंयोगपूर्वः, तस्य असंयोगपूर्वस्य इति सिद्धम्। इत्येवं त्रिपदात्मकमिदं सूत्रम्। इणो यण् इत्यतः यण् इत्यनुवर्तते। अचिष्णुधातुब्रवाम् अचि इत्यनुवर्तते, पुनः धातोः इत्यपि अनुवर्तते। श्नुभ्रु इति नानुवर्तते, तत्र इवर्णत्वाभावात् असम्भवात् नानुवर्तते। तत्र
क्रियते तत्र सूत्रार्थे कार्यमेवं क्रियते धातोः इति आवर्तते वारद्वयम् एकं धातुग्रहणं असंयोग इत्यत्र संयोगांशे अन्वेति नैभिन्ने संयोगांशे अन्वेति अपरत्र धातु तत् अपरत्र स च अवयवषष्ठ्यन्तं स्वीक्रियते एकाविषष्ठि विषयभेदात् भिद्यते इत्यतः एकं धातुग्रहणम् अवयवषष्ठ्यन्तम् अपरं धातुग्रहणं स्थानषष्ठ्यन्तम् अवयवषष्ठ्यन्तं धातुग्रहणं संयोगांशे अन्वेति तत्र भवति धात्वयवसंयोगपूर्वः इति भवति तद्भिन्नः धात्वयवसंयोगभिन्नः तस्य धात्वयवसंयोगभिन्नस्य इति सूत्रार्थे फलति इत्युक्ते धात्वयवसंयोगपूर्वो न भवति इत्यर्थः तादृशस्य इत्यर्थः पुनः एः इत्युक्ते इवर्णस्य इत्यर्थः स च पुनः द्वितीयं धातुग्रहणं स्थानषष्ठ्यन्तम् एः इत्यत्र विशेष्यते तत्र विशेषणत्वात् इ इत्येतदस्य इ इति वर्णस्य इत्यस्य एः इत्येतदस्य तदन्तविधिर्भवति येन विधिसदन्तस्य इति सूत्रेण तस्मात् इवर्णान्तस्य धातोः इत्यर्थः फलति पुनः इदं सूत्रम् अङ्गाधिकारे अस्ति ततः अङ्गस्य इत्यधिक्रियते तस्मात् अनेकाचः इत्युक्तं खलु तदत्र सामानाधिकरण्येन अन्वेति अनेकाचः अङ्गस्य इत्यर्थः यच्च धातोरित्यत्र विशेष्यते अतः धातोरित्येतदस्य विशेष्यस्य धातोरित्येतद् विशेष्यम् अन्यस्य कृते विशेषणं भवति तस्मात् तत्रापि तदन्तविधिर्भवति तत्र सूत्रार्थः फलति इवर्णान्तः यः धातुः तदन्तस्य अनेकाचः अङ्गस्य इत्यर्थः यण् इति प्रथमान्तम् अनुवर्तते इत्यतः तद्विधेयम् यण् स्यात् इत्युक्तम् पुनः अचि इति अनुवृत्तम् अस्ति अङ्गस्य इत्यस्ति इत्यतः प्रत्ययः इति आक्षिप्यते यतोहि अङ्गसंज्ञा प्रत्यये परे तदादिशब्दस्वरूपस्यैव भवति इत्यतः प्रत्ययः इत्याक्षिप्यते च अचि इत्येतदत्र प्रत्यये इत्यावर्तते स च अचि इत्यस्य विशेष्यं भवति अतः विशेषणाद्वात् अचि इत्यपि सप्तमी अस्ति इत्यतः तदादिविधिर्भवति तदन्तविधिर्न भवति तस्मात् अजादौ प्रत्यये परे इत्यर्थः स च अचि इति परसप्तमी स्वीक्रियते अतः अजादौ प्रत्यये परे इति यदा सूत्रार्थः एवं फलति धात्वयवसंयोगपूर्वो न भवति यः इवर्णः तदन्तो यो धातुः तदन्तस्य अनेकाचः अङ्गस्य यण् स्यात् अजादौ प्रत्यये परे इति प्रकृते च कुमारी औ इत्यत्र उक्तं खलु क्विबन्ताः धातुत्वं न जहति इत्यतः कुमारी इति अपि धातुरेव प्रातिपदिकत्वम् अस्ति चेदपि सूक्तम् उत्पन्नं चेत् इदं धातुत्वम् अस्ति एव अत्र कुमारी इति शब्दस्वरूपे अतः धातुत्वमस्ति अतः अत्र धात्वयवत्वम् अस्ति तच्च इदानीं धात्वयवसंयोगपूर्वो न भवति इति इह इत्यस्य विशेषणमेव अतः धात्वयवसंयोगपूर्वो न भवति इह इवर्णः इत्यस्ति इदानीं कुमारी इति धात्वयवे इकारात् संयोगपूर्वत्वं नास्ति इकार इत्येतदस्मात् संयोगपूर्वत्वं नास्ति इदं तदन्तो यो धातुः इत्युक्ते कुमारी इति तदन्तो यो धातुः तस्य अनेकाचः अङ्गस्य इदानीम् एकाच नास्ति अनेकाच् अस्ति ततः तस्य अङ्गस्य इकारस्य स्थाने अलोन्त्यस्य इत्यनेन अन्त्यस्यैव इत्युक्ते इकारे अत्रैव अस्ति अतः इकारस्य यण् स्यात् अजादौ प्रत्यये परे औ इति प्रत्यये परे तस्य यणादेशः भवति कुमार्यौ इति सिद्ध्यति एवञ्च कुमार्यः कुमार्यौ कुमार्यः शसि च कुमार्यः हे कुमारी इत्यत्र संबोधने सुत्वमस्ति सु इति अस्ति अजादित्वं नास्ति इत्यतः तत्र न भवति अमी शसि च कुमार्यं कुमार्यः इत्यादौ एव रूपं सिद्ध्यति अत्र एवञ्च प्रधिशब्देपि प्रध्यायति इति प्रधिः इत्यत्रापि तद्वदेव कुमारीवदेव यणादेशो भवति इयं बाध्यते यणादेशेन पुनः अस्मिन् सूत्रे उक्तम् असंयोगपूर्वस्य इति धात्वयव संयोगपूर्वस्य धातुना संयोगपूर्व इत्येतद् विशेषणम् असंयोगपूर्वस्य इति धातु इति विशेषणम् अवयवषष्ठ्यन्तं विशेषणं तस्मात्
अत्र उन्नीयति इति उन्नीः इति उच्यते। उन्नी इति शब्दः, तत्रापि उन्यौ उन्यः इत्यादि रूपं दृश्यते। तत्र कथं? तदा उच्यते धातुना संयोगस्य विशेषणात् अत्र तु भवत्येव, यतोहि अत्र धातूपसर्गयोः एव अत्र संयोगः अस्ति। वस्तुतः धात्वैव संयोगो नास्ति, धातु उपसर्गयोः अत्र संयोगः अस्ति इत्यतः अत्र कार्यम्, अत्र यणादेशः भवति। अनेकाच इत्यपि एकं पदम्। अनेकाच इति पदं किमर्थं? मास्तु अनेकाच इति नोच्यते चेत् सूत्रार्थः भवति धात्तवयव संयोगपूर्वो न भवति ह इवर्णः तदन्तो यो धातुः तदन्तस्य अङ्गस्य यण् स्यात् अजादौ प्रत्यये परे इत्येवम् अर्थः स्यात्। यथा सति नी नियौ नियः इति अस्ति। नी इति शब्दस्वरूपं, तत्रापि यन् स्यात् चेत् न्यौ न्यः इति अनिष्टम् आपद्येत। तत्र मा भवति इति तदर्थम् अनेकाचः इत्युक्तम्। अनेकाचः अङ्गस्य इत्येव वक्तव्यम्। अनेकाचः अङ्गस्य इत्युच्यते चेत् तत्र एकाच एव अङ्गमस्ति, अतः तत्र न भवति इत्यर्थः। पुनः असंयोगपूर्वस्य इत्यपि पदं, तस्य का आवश्यकता सूत्रे? तदा उच्यते सुश्रियौ सुश्रियः, सुष्ठु श्रीः इति सुश्री इति उच्यते। तत्र औ प्रत्यये परे, तत्रापि सुश्रियौ सुश्रियः इति अनिष्टं मा भवतु इत्यर्थम् असंयोगपूर्वस्य इति वक्तव्यम्। येन सुश्रियौ सुश्रियः इत्यादि सिद्ध्यति। अस्मिन् एरनेकाचो संयोगपूर्वस्य इत्यस्मिन् सूत्रे एकं वार्तिकं पठितं। घतिकारकपूर्वपदस्यैव इष्यते इति। घतिकारकपूर्वपदस्यैव इष्यते इति अस्ति। तत्रैव परिष्कृतं दीक्षितैः लिखितं घतिकारकेतरपूर्वपदस्य यण् इष्यते इति। नाम घतिपूर्वपदमस्ति, कारकपूर्वपदत्वम् अस्ति चेदेव अत्र यण् भवति, अन्यथा न भवति इत्यर्थः। तेन किं चेत् शुद्धाधिः यस्य सः शुद्धधिः इति अस्ति, तत्र मा भवतु शुद्धध्यौ शुद्धध्यः इति। तत्र गतिपूर्वपदत्वं नास्ति शुद्धः इति, नापि कारकपूर्वपदत्वम् अस्ति इत्यतः अत्र इयङ्गेव भवति, यणादेशः न भवति। हा, किन्तु शुद्धं ध्यायति वा शुद्धं ब्रह्मं ध्यायति इत्येवमस्ति चेत् तत्र तु यणादेशः भवति। तत्र कारक इत्युक्ते कर्मपूर्वपदत्वम् अस्ति इत्यतः तत्र यणादेशादिकं कार्यं भवति। किन्तु शुद्धाधिः इत्यस्मिन् अर्थे यः शुद्धधिशब्दः प्रचलति तत्र तु यणादेशादिककार्याणि न भवन्ति, यणादेशसम्बद्धानि कार्याणि न भवन्ति इत्यर्थः। कथं तर्हि अत्र पुनः पूर्वपक्षिणः आशङ्कते, भवता उक्तं गतिकारकेतरपूर्वपदस्यैव यण् गतिकारकेतरपूर्वपदस्य ण्येष्यते इत्युक्तं। गतिकारकपूर्वपदस्यैव इष्यते चेत् कथं तर्हि दुर्धियः वृश्चिकभियः इति शङ्का जायते। यतोहि दुर् इत्यस्य गतिसंज्ञा अस्ति, यतोहि तत् प्रादिरस्ति, प्रादीनां गत्युपसर्गसंज्ञा अस्ति, अत्र स्यात् खलु वृश्चिकभिः वृश्चिकभिः। तत्र पञ्चमी अपादानत्वम् अस्ति, अत्र कारकत्वम् अस्ति, कारकत्वात् तत् पूर्वपदत्वमपि अस्ति, तस्मात् यणादेशः स्यात्। कथं न भवति? दुर्ध्यौ दुर्ध्यः वृश्चिकभ्यौ वृश्चिकभ्यः वृश्चिकभ्यौ दुर्ध्यौ दुर्ध्य इत्येवं स्यात् खलु? नैव, न भवति। किमर्थम् उच्यते? तदेव दीक्षिते उक्तम् उच्यते। किमित्युक्ते धीशब्दं प्रति दुर् इत्यस्य गतित्वमेव नास्ति। कथं नास्ति इत्युक्ते तत्र एकः नियमः, यत् क्रियायुक्ताः प्रादयः तं प्रत्येव तेषां गत्युपसर्गसंज्ञाः इत्युक्ते अत्र पुनः दीक्षितैः तत्र विग्रहोऽपि प्रदर्शितः शङ्कां पालयितुं। दुःस्थिताधिः यस्य सः दुर्धिः इति उच्यते। दुःस्थिताधिः इत्युक्ते इदानीं दुर्धिः इत्यत्र धीशब्दं प्रति यत्र नाम यदा दुर् इति चेत् तदा एव दुर् इत्यस्य गति संज्ञा भवति। दुःस्थित इदानीं स्था धातुं प्रति दुर् इत्येतदस्य गतिसंज्ञा अस्ति। धी इत्येतं नाम धी धातुं प्रति दुह् इति
उपसर्गस्य गतिसंज्ञत्वं नास्ति इत्यतः अत्र गतिपूर्वपदत्वं नास्ति इत्यतश्च अत्र यणादेशो न भवति इति समाधानं दत्तम्। कथं तर्हि वृश्चिकभिः न उच्यते। वृश्चिकाभिः इत्यत्र अपादानत्वं वक्तुं न शक्यते। यतोहि अपादानत्वं कदा भवति, यत्र विश्लेषो भवति। वृक्षात् पर्णं पतति इत्यत्र एकत्र विश्लेषः भवति, एकत्र संयोगः भवति। विश्लेषणत्वम् अपेक्षते इत्यतः इदानीं वृश्चिकाभिः इत्यत्र बुद्धिकृतं भयमस्ति। अतः बुद्धिकृतम् अपादानत्वं सम्पाद्य तत्र अस्मभिर्कारकम् आनेतुं न शक्यते। बुद्धिकृतम् अपादानत्वं न भवति, विश्लेषकृतम् अपादानत्वमेव स्वीक्रियते शास्त्रे। तस्मात् अत्र वृश्चिकः वृश्चिकसम्बन्धिभिः इत्येव स्वीकर्तव्यं। चेत् षष्ठी जातं, षष्ठीसमासः बुद्धिकृतम् अपादानं न स्वीक्रियते चेत् किं बुद्धिकृतम् अपादानत्वं न स्वीक्रियते। एवं बुद्धिकृतं अपादानत्वं न स्वीक्रियते। बौद्धः पदार्थः स्वीक्रियते खलु। बौद्धम् अपादानं स्वीकृत्य पञ्चमी विधायकानां सूत्राणां खण्डनम् अस्ति खलु। एवं बुद्धिकल्पितम् अपादानत्वं न स्वीकर्तव्यम् इत्युक्ते। अस्तु अग्रे वदन्तु। अतः अत्र षष्ठीसमासः स्वीकृतः। बुद्धिसम्बन्धिनीभिः इत्येवमुच्यते। तस्मात् वृश्चिकभिः इति नाम वृश्चिकसम्बन्धिनीभिः वृश्चिकभिः इत्युक्तम्। अत्र सम्बन्धि इति उत्तरपदलोपो भवति, वृश्चिकभिः इति सिद्ध्यति। अतः अत्र अपादानत्वम् इत्युक्ते षष्ठी तु कारकेणान्तरः भवति, शेषषष्ठी उच्यते, भिन्ने षष्ठी भवति इत्यतः अत्र कारकत्वभावात् अत्रापि यण्कार्यं न भवति, अत्र यङादेशः एव भवति इत्युक्तम्। वृश्चिकभ्यो वृश्चिकभ्यः इत्येवम् अत्र अनेकाचो संयोगपूर्वः इत्येव वक्तव्यम्, इत्येव सुवचमिति बहुभिः व्याख्याकारे उक्तं। किन्तु स्पष्टार्थम् एरनेकाचो संयोगपूर्वस्य इति सूत्रमपि शुद्धमेव इत्युक्त्वा विरम्यते दासेन। कथम् एरनेकासु संयोगपूर्वः इत्यस्य माने सति कुत्र अन्वयः संयोगपूर्वः इत्यस्य? न ज्ञातम् इत्युक्ते एरनेकासु संयोगपूर्वः इति सूत्रयितुम् उचितम्। एरनेकाचो न, अनेकाचो संयोगपूर्वः इति। अनेकासु इति सुन्दरम्। अग्रिमः धन्यवादाः महोदयेभ्यः। अग्रिमः किञ्चित् तत्र क्रमः परिवर्तितः। यः अग्रिमा प्रवक्त्री आसीत् तस्याः किञ्चित् कार्यविशेषत्वात् इदानीं तत्र ध्वनिः न श्रूयते, तत् अनिमेट् कृत्वा वक्तव्यं। क्षम्यः। तत्र किञ्चित् क्रमः परिवर्तितः। यः अन्तिमा प्रवक्त्री आसीत् तस्याः कार्यविशेषत्वात् सम्प्रति तस्याः क्रियते। इदानीं सुश्रीवंशिका प्रार्थ्यते स्वकीयं विषयं प्रस्तौतु इति। धन्यवाद। नमस्तस्मै गणेशाय यत् कण्ठः पुष्करायते मदाभोगगन्ध्वानो नीलकंठस्य तांडवे। सभी को मेरा नमस्कार। आज का मेरा विषय है दश रूपक में कथा वस्तु। आवाज आ रही है? जी। तो मैं अपना विषय प्रेजेंटेशन के माध्यम से प्रस्तुत करूंगी। तो अभी मैं स्क्रीन शेयर कर रही हूँ। जी, स्क्रीन शेयर हो रही है मेरी? जी महोदय। ठीक है।
तो आज का मेरा विषय है दश रूपक के अनुसार कथा वस्तु। तो सबसे पहले हम ये समझेंगे कि दश रूपक की उत्पत्ति कैसे हुई है और इसका मतलब ये कहाँ से आया है। तो सबसे पहले ब्रह्मा जी ने नाट्य वेद की रचना की, जिसमें चारों वेदों से थोड़ा थोड़ा उनका सार लिया गया और नाट्य वेद, जिसे पंचम वेद भी कहा जाता है, उसकी रचना हुई, जिसमें चारों वेदों से थोड़ा थोड़ा सार लिया। जैसे पाठ्य को ऋग्वेद से लिया, गीत को सामवेद से लिया, अभिनय को यजुर्वेद से लिया और रस को, जो रस होते हैं नाटक में या नाट्य में, वो उन्होंने अथर्ववेद से ग्रहण किए। तो इन चारों को मिलाकर एक पंचम वेद की रचना हुई, जिसे हम नाट्य शास्त्र कहते हैं वो। तो नाट्य शास्त्र जो भरत मुनि के द्वारा बताया गया है कि उन्होंने उसकी रचना की है, उसी के आधार पर धनंजय जी ने दश रूपक की रचना की। दश रूपक के नाम से ही हमें ये समझ आ जाता है कि इसमें दश और रूपक, दश रूप का वर्णन हुआ है। जो रूपक है जिसके अंतर्गत नाटक, प्रकरण ये सब आते हैं। तो दश रूपक में जो दश रूपक है वो किस प्रकार भेद अलग है एक दूसरे से, वो उसके तीन आधार माने जाते हैं जो उनके भेदक तत्व है। तो सबसे पहले है वस्तु, दूसरा नेता और तीसरा रस। कि किसी भी मतलब नाटक है, प्रकरण है, वो एक दूसरे से किस प्रकार भिन्न है, वो उसके वस्तु पे, उसकी जो कथा वस्तु है उस पे, और रस पे कि उसमें कौन सा रस है नाटक में, और उसमें नेता जो है उस नेता के गुण कैसे हैं, वो धीरोदात्त है, धीर प्रशांत है। तो उस आधार पर हम रूप में भेद करते हैं कि किसमें वस्तु है, वस्तु किस प्रकार बताई गई है, और रस किस प्रकार है, वीर रस है या फिर श्रृंगार रस है। तो ये तीन भेदक तत्व है, वस्तु, नेता और रस। इनमें से आज जो मेरा विषय है वो है वस्तु, कि किसी भी नाटक में जो कथा वस्तु होती है, जो उसकी मुख्य नींव होती है, वो किस प्रकार है और वो कैसे कैसे नाटक में होनी चाहिए, जो दश रूपक में बताई गई है, वो आज हम समझेंगे। तो दश रूपक मुख्यतः चार प्रकाशों में विभक्त है। प्रथम प्रकाश में रूपक की वस्तु है अर्थात कथा वस्तु बताई गई है। द्वितीय प्रकाश में नायक नायिका के भेद बताए गए हैं, भेद और प्रभेद उनके, कि कैसी नायिका होनी चाहिए और कैसा नायक होना चाहिए, उनमें क्या क्या गुण होने चाहिए। तृतीय प्रकाश में दश रूपकों का स्वरूप और उनका निरूपण किया गया है, कि जो हमारे ये दश रूपक है जिसमें नाटक, प्रकरण, भाण, डीम, संबकार, विधि, अंक, इहामृग, प्रहसन ये आते हैं, कि ये किस प्रकार एक दूसरे से भिन्न है। चतुर्थ प्रकाश में रस विचार को बताया गया है कि किस प्रकार इनमें रस होता है और हम रस की अनुभूति करते हैं। तो पहले कथा वस्तु है। कथा वस्तु दश रूपक के अनुसार बताई गई है कि वस्तु च द्विविधा, की वस्तु दो प्रकार की होती है। वो दो प्रकार की कथा वस्तु कैसे है। फिर इसमें दूसरी कारिका आती है कि तत्र अधिकारिकम मुख्यम अंगम प्रासंगिकम बिंदुः, कि तत्र अधिकारिकम, आधिकारिकम, कि जहाँ आधिकारिक है मतलब आधिकारिक और प्रासंगिक, ये दो कथा वस्तु इसमें बताई गई है। दोनों तत्र अधिकारिकम मुख्यम, कि जो मुख्य है, मुख्य कथा होती है किसी भी नाटक में, जो मुख्य कथा है वो आधिकारिक कथा होती है, और मुख्य जो कारिका है तत्र अधिकारिकम मुख्यम अंगम प्रासंगिकम बिंदु, मुख्यम अंगम मतलब अंग और प्रासंगिकम, जो उसका अंग होता है मुख्य कथा वस्तु का, वो होती है प्रासंगिक कथा वस्तु। जैसे कि देख पा रहे हो आप स्क्रीन पे, तो दो मैंने बताई है यहाँ पे, कि एक वस्तु योजना की दृष्टि से कथा वस्तु का विभाजन किया गया है और दूसरा वर्णन की दृष्टि से कथा वस्तु का विभाजन किया गया है।
तो वस्तु योजना की दृष्टि से जो है वो आज हम विस्तृत पढ़ेंगे, और जो वर्णन की दृष्टि से है वो मैं थोड़ा बता देती हूँ कि इसमें सूच्य और दृश्य होता है। पहले क्या था, जब स्टेज पे कोई भी नाटक दिखाया जाता था तो उनके कुछ नियम थे कि उसमें कुछ दिखा सकते हो आप, जैसे स्टेज पे था कि कभी भी मृत्यु को नहीं दिखाया जाएगा। तो उसी के अनुसार उन्होंने वर्णन की दृष्टि से कथा वस्तु का विभाजन किया कि एक सूच्य और एक दृश्य। सूच्य में होता है कि जैसे मृत्यु को स्टेज पर नहीं दिखाया जा सकता, तो वहां पे उसकी सिर्फ सूचना दी जाती थी कि वो राजा है और उसकी मृत्यु हो गई, वो दिखा नहीं सकते हो आप। और दृश्य में होता था कि जो आप सामने उस कथा को या उसे जो परफॉर्म हो रहा है उसे देखते थे। तो दूसरा है ये जो हम आज समझेंगे, आधिकारिक और प्रासंगिक। ये मैंने बता दिया, वस्तुच द्विविधा की वस्तु दो प्रकार की है, आधिकारिक और प्रासंगिक। अब ये देखिए, आधिकारिक जो होती है वो मुख्य कथा होती है। जैसे रामायण की कथा का मैंने इसमें पूरा उदाहरण लिए हैं कि एक ही कथा से हम समझें, और रामायण की जो कथा है वो सबको पता ही होती है, उसी के अनुसार देखेंगे। जो आधिकारिक कथा वस्तु है वो मुख्य है, जैसे राम और सीता का जो वृत्तांत इसमें है, जो उनकी कथा है वो शुरू से लेके आखिरी तक, वो अंत तक उसमें राम और सीता का वर्णन है, और उसमें इन्हें फल प्राप्ति भी होती है। तो ये पूरी जो रामायण है इन्हीं पर आधारित है, इसलिए जो इनकी कथा है वो आधिकारिक होगी। जो देखो, अधिकार जो होता है, अधिकार का मतलब होता है किसी पे स्वामित्व का भाव होना या उसका स्वामी होना, और जो उसका स्वामी होता है उसे हम अधिकारी कहते हैं। और उस अधिकारी के द्वारा जो फल सिद्धि के लिए व्यापार किया जाता है या कार्य किया जाता है उसे हम आधिकारिक कहते हैं। तो मुख्य कथा जो है इसमें वो आधिकारिक कथा वस्तु है, जो आगे तीन प्रकार की होती है, प्रख्यात, उत्पाद्य और मिश्र। प्रख्यात कथा वस्तु होती है हमारी जो ऐतिहासिक कथा वस्तु होती है, जो इतिहास से हो। और उत्पाद्य कथा वस्तु जो होती है उसमें जो हमारी कल्पित कथा वस्तु हो, कवि कल्पित हो, तो वो होती है हमारी उत्पाद्य कथा। और मिश्र, जिसमें थोड़ा ऐतिहासिक हो और थोड़ा कवि कल्पित हो, ऐसी जो कथा वस्तु होती है उसे कहते हैं मिश्र कथा वस्तु। उसके बाद प्रासंगिक कथा वस्तु जो है, प्रासंगिक कथा वस्तु आधिकारिक कथा वस्तु का ही एक अंग है। जिस प्रकार हम कहे कि जो हमारी आत्मा है वो अंग ही है, और जो हमारे हाथ है, पैर है, वो सब उसके अंग है। उसी की तरह आधिकारिक जो मुख्य कथा वस्तु है उसका जो अंग है वो प्रासंगिक है। प्रासंगिक में कैसी कथा वस्तु होती है कि जो मुख्य कथा वस्तु है उसमें फल सिद्धि के लिए वो सहायक हो, और स्वयं का भी उसका कुछ फल हो, उस स्वयं भी उसकी फल सिद्धि हो। तो ये भी दो प्रकार की होती है, एक पताका और प्रकरी। जो पताका कथा वस्तु है इसमें रामायण के आधार पर अगर हम उदाहरण देखें, जैसे सुग्रीव और बाली का जो वर्णन इसमें आया है वो प्रासंगिक कथा वस्तु के अनुसार है, वो उसी के अंतर्गत आता है। तो जैसे बाली का वध हुआ था और सुग्रीव को राज्य प्राप्ति हुई थी, तो पताका में मुख्यतः क्या होता है कि जो पताका की कथा वस्तु होती है उसका जो नायक होता है उसका स्वयं का भी प्रयोजन होता है जिसकी सिद्धि होती है, और वो जो आधिकारिक कथा वस्तु का जो नायक है उसकी फल सिद्धि के लिए भी सहायक होती है। उसका स्वयं का भी प्रयोजन होगा और जो मुख्य नायक है उसके फल सिद्धि के लिए भी सहायक होगा। जो प्रकरी कथा वस्तु होती है, प्रकरी कथा वस्तु में जो नायक होता है प्रकरी कथा का, उसका स्वयं का कोई प्रयोजन नहीं होता, वो केवल आधिकारिक
वस्तु का जो नायक है उसी की फल सिद्धि के लिए सहायक होता है। जैसे जटायु का जो वर्णन आता है, जब सीता जी का अपहरण होता है तो उसमें जटायु का जो वर्णन है उसमें स्वयं की उनकी कोई फल सिद्धि नहीं है, लेकिन जो मुख्य नायक है उनके साथ उनकी जो फल, उनके साथ जो सहायक हुए हैं वो फल सिद्धि में, तो वो है प्रकरी कथा वस्तु। इसी में हम जो सबरी का वर्णन आता है वो भी देख सकते हैं, उसमें भी उनका स्वयं का कोई प्रयोजन नहीं है कि मुझे ये प्राप्त हो जाए, लेकिन वो जो मुख्य नायक है उनके साथ सहायक होती है, उनके उद्देश्य में सहायक है। तो इस प्रकार दो कथा वस्तु है मुख्यतः, आधिकारिक और प्रासंगिक। दोनों ही प्रख्यात, उत्पाद्य और मिश्र तीन तीन प्रकार की होती है। पताका भी तीन प्रकार की है और प्रकरी भी तीन प्रकार की होती है। अब पताका के ही प्रसंग में एक शब्द आता है पताका स्थानक। पताका के प्रसंग में पताका स्थानक आता है। अब पताका स्थानक क्या है कि जो आने वाली कथा वस्तु है, जो आने वाला, जैसे हम कह देते हैं कि मतलब कोई स्टोरी चल रही है और उसमें पहले कोई ये थोड़ा सा हिंट दे कि अब आने वाली स्टोरी ये होने वाली है, तो पताका स्थानक का मतलब होता है कि वो आगंतुक कथा का हमें थोड़ा सा हिंट दे कि ये कथा अब आने वाली है, तो वो पताका स्थानक होती है। जैसे अगर कोई भी वर्णन हम ले, नायक नायिका को कहेगा कि सूरज ढल रहा है, मैं फिर कल से सूर्य उदय होगा, तो उसमें दो आ जाता है कि सूर्य तो अब ढल रहा है लेकिन कल जब सूर्य उदय होगा और नायक भी फिर दोबारा आएगा, तो उसमें आगंतुक कथा वस्तु का पहले ही वर्णन कर दिया जाए, वो होती है हमारी पताका स्थानक, जो पताका के ही प्रसंग में आती है। तो आज ये दो मैंने बताई है, इससे और ज्यादा बताती तो थोड़ा टाइम भी और ज्यादा हो जाता। जी महोदय, धन्यवाद। जो मेरी त्रुटि रही हो उसे मुझे जरूर बताइएगा। अस्तु, धन्यवादाः सुश्री। सम्प्रति म्यूट् धन्यवादाः धन्यवादाः सुश्री। सम्प्रति शिवम् ओझा महोदयाः विनिवेद्यन्ते, अन्तिमाः अस्ते, स्वकीयं वक्तव्यं प्रस्तौतु इति। ते सन्ति किमत्र? श्रीगुरुभ्यो नमः। लक्ष्मीनाथसमारम्भां नाथयामुनमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। अत्रोपस्थितान् सर्वान् विदुषः प्रणम्य चलच्चित्रं अर्थवत् किञ्चित् नाम निवेदनमस्ति। तत् किमस्ति, चलच्चित्रग्राहकयन्त्रं तथा सम्यक् नास्ति, अतः प्रार्थ्यन्ते एवमेव। सम्प्रति अर्थवद्धातुरप्रत्ययः प्रातिपदिकम् इति सूत्रम् अधिकृत्य यथामति वक्त्येयं रामानुजदासः। अर्थवत् धातुरप्रत्ययः प्रातिपदिकम्। प्रातिपदिकम् इति विधेय परं प्रथमान्तं, तत्र अर्थवद् इत्यस्य सोद्देशताकत्वसम्बन्धेन अन्वयः, नाम अर्थवद् विशिष्टं प्रातिपदिकम्। अधातुः अप्रत्ययः इति अस्ति, नाम धातुभिन्नः प्रत्ययभिन्नः, न धातुः अधातुः। केन सम्बन्धेन अन्वयः सोद्देश्यताकत्वसम्बन्धेन, नाम अर्थवन्तम् उद्दिश्य प्रातिपदिकसंज्ञा भवति। प्रातिनिधिके अन्वयः। हाँ एवं सोद्देश्यताकत्वसम्बन्धेन अर्थवत् इत्यस्य अन्वयः। अग्रे चलामि वा? आम् अग्रे। न धातुः अधातुः, नय तत्पुरुषसमासः, नयर्थो भेदः, नाम धातुप्रतियोगिकभेदः। अस्य नाम धातुप्रतियोगिकभेदस्य स्वरूपसम्बन्धेन अर्थवत् इत्यत्र अन्वयः, एवञ्च धातुप्रतियोगिकभेदविशिष्टं यद् अर्थवत् तत् प्रातिपदिकम् इति फलितम्। एवमेव न प्रत्ययः अप्रत्ययः, अत्रापि
प्रत्ययप्रतियोगिभेदविशिष्टं यद् अर्थवत् तत् प्रातिपदिकम् इति भवति। नाम स्वरूपसम्बन्धेन एव अन्वयः। पुनश्च अप्रत्ययः इत्यस्य आवृत्तिः क्रियते प्रत्ययान्त तदा आवृत्त्या अप्रत्ययघटकप्रत्ययः प्रत्ययान्तपरम् इति बोध्यते। नाम प्रत्यांत इत्युक्ते प्रत्यांत तदादिः तथा सति एवं भवति प्रत्यांत तदादि प्रतियोगिक भेद विशिष्टं यद् अर्थवत्। एवं जातं धातु प्रतियोगिक भेद विशिष्टं यद् अर्थवत्, प्रत्यय प्रतियोगिक भेद विशिष्टं यद् अर्थवत्, प्रत्यांत प्रतियोगिक भेद विशिष्टं यद् अर्थवत् इति जातं। किं नाम प्रत्यांत तदादित्वम् इति चेत् प्रत्यय विशिष्टत्वं प्रत्यांत तदादित्वं वैशिष्ट्यञ्च स्वनिष्ठ अन्त्यावयवता निरूपकत्वं स्वनिष्ठ विधेयता निरूपित उद्देश्यताश्रयनिष्ठ आद्यवयवता निरूपकत्वम्। अस्य यदि समन्वयं पश्यामः चेत् यथा राज्ञः इति अस्ति, राजन्ङस् इति अस्ति, अत्र प्रथमं वैशिष्ट्यं दत्तं स्वनिष्ठ अन्त्यावयवता निरूपकत्वम् इति। स्व इति पदेन प्रत्ययः गृह्यते, स्वनिष्ठ नाम प्रत्ययनिष्ठ अन्त्यावयवता निरूपकत्वं राजन्ङस् इति समुदाये अस्ति। पुनश्च द्वितीयं वैशिष्ट्यं दत्तं स्वनिष्ठ विधेयता निरूपित उद्देश्यताश्रयनिष्ठ आद्यवयवता निरूपकत्वम्। अत्रापि स्व इत्युक्ते स्वनिष्ठ इत्युक्ते प्रत्ययनिष्ठ निष्ठाया विधेयता, तन्निरूपिता या उद्देश्यता तदाश्रयः राजन् इति अस्ति। तन्निष्ठ नाम राजन्निष्ठ आद्यवयवता निरूपकत्वम् अपि राजन्ङस् इति समुदाये अस्ति इति प्रत्यांत तदादित्वस्य समन्वयः नाम वैशिष्ट्यस्य समन्वयः। एवञ्च स्वनिष्ठ अन्त्यावयवता निरूपकत्वं तथा च स्वनिष्ठ विधेयता निरूपित उद्देश्यताश्रयनिष्ठ आद्यवयवता निरूपकत्वम् एतद् उभयसम्बन्धेन यः कश्चित् प्रत्ययविशिष्टः सैव प्रत्यांत तदादिः तद्भिन्नं यदर्थवत् तत्प्रातिपदिकं भवति इति फलितम्। नाम एवं वक्तुं शक्यते धातुभिन्नत्वावच्छिन्न प्रत्यांत तदादिभिन्नत्वावच्छिन्न अर्थवत् शब्दस्वरूपं प्रातिपदिक संज्ञां लभते इति। अत्र शब्दस्वरूपम् इति विशेष्यम् अध्याहर्यम्। इदानीं कश्चित् शङ्कते सकृत् उच्चारितः शब्दः सकृदेव अर्थं गमयति, कथं भवद्भिः अप्रत्ययः इत्यनेन प्रत्यांत भिन्नं प्रत्यांत तदादि नाम प्रत्यय भिन्नं प्रत्यांत तदादि भिन्नम् इति किमर्थं स्वीकृतं, कथं च स्वीकृतं चेत् उच्यते अत्र आवृत्तौ कृतद्धित समासाश्च इति सूत्रे तद्धितग्रहणं मानं। यदि प्रत्ययान्त पर्युदासः न क्रियते तदा तद्धितान्तग्रहणं व्यर्थं स्यात्, नाम तद्धितान्तस्य संज्ञाविधानं व्यर्थं स्यात्। ननु कृदन्तस्य संज्ञाविधानं किमर्थं व्यर्थं न इति चेत् कुर्वन्ताः विजन्ताः विडन्ताः धातुत्वं न जहति प्रातिपदिकत्वं लभन्ते इति अनुशासनमस्ति। अतः लिह इत्यादौ प्रातिपदिके धातुत्वे सति धातुपर्युदासान् निषेधे प्राप्ते प्रातिपदिक संज्ञा स्यात्, यथा स्यात् तदर्थं कृद्ग्रहणं। तद्धितग्रहणे प्रश्नः अस्ति। तत्र औपगव इत्यादिषु प्रत्यय भिन्नत्वम् अस्ति, धातु भिन्नत्वं च अस्ति। यदि प्रत्यांत परिभाषा न क्रियते तदा पूर्वसूत्रेणैव सिद्धे परसूत्रे नाम कृतद्धित समासाश्च इति सूत्रे तद्धितान्तग्रहणं व्यर्थं स्यात्। व्यर्थं तत् एवं ज्ञापयति अप्रत्ययः इति तन्त्रनिर्देशः। ननु संज्ञाविधौ प्रत्यांतग्रहणे तदन्तग्रहणं नास्ति, अतः तद्धित इत्यनेन तद्धितान्त तदादि नैव ग्राह्यः अपि तु तद्धितमात्रं ग्राह्यं। तद्धितमात्रग्राह्ये तु अस्ति सार्थकता। कीदृशी सार्थकता इति चेत् इदम् इत्यनेन अधुना इति सूत्रेण अधुना प्रत्यये अधुना इति रूपं भवति। अधुना इति इदानीं प्रत्ययमात्रम् अवशिष्यते। इदम् इत्यस्य स्थाने इस् आदेशो भवति, तस्य इकारस्य लोपोऽपि भवति। अधुना इत्येव प्रत्ययमात्रम् अवशिष्यते। अधुना इत्यस्य प्रातिपदिकसंज्ञाकरणाय आवश्यकं तत्र तद्धितग्रहणम्। अतः कथं व्यर्थीभूय ज्ञापयति इति उक्तं चेत् अत्र समाधानं दीयते। अर्थवत् इति पूर्वसूत्रे अर्थवत् इति यत् पदं तत्र तत् अर्थवत् इति पदं परसूत्रे अनुवृत्त्यर्थम्। अतः अनुवृत्तिसामर्थ्यात्
तद्धितपदं तद्धितान्तपदं नाम कृत् तद्धितपदं कृदन्त तद्धितान्तपदं च। एवं सति तत्र सुप्तिङन्तम् अर्थवत् इत्यस्य अनुवृत्तौ किं मानम् इति चेत् सुप्तिङन्तं पदमिति सूत्रस्थभाष्यमेव प्रमाणम्। तत्र सुप्तिङन्तम् इत्यस्मिन् सूत्रे भाष्यकारैः एवम् उक्तं कृत्तद्धित समासाश्च इति सूत्रे अन्तर्ग्रहणं कार्यं न कार्यम् अर्थवत् इति वर्तते नाम क्रियते व्याख्यातम् अनुवर्तते इति नाम अर्थवत् इति वर्तते न केवलाः कृत् तद्धितो वा अर्थवन्तः अपि तु कृदन्तः तद्धितान्तश्च अर्थवन्तः इति तथा तस्य नाम भाष्यस्य तथा अर्थः। एवं सति तद्धितपदं तद्धितान्तपरम् एव तद्धित इति पदम् एवं ज्ञापयति पूर्वसूत्रे अप्रत्ययः इति तन्त्रनिर्देशः। अस्तु अप्रत्ययः नाम धातुं प्रत्ययं प्रत्यान्तं च वर्जयित्वा अर्थवत् शब्दस्वरूपं प्रातिपदिकसंज्ञम् इति आगतम्। इदानीम् अर्थवत् इति किमर्थम् इति चेत् धनं वनम् इत्यादौ प्रतिवर्णसंज्ञा मा भूत् नाम धनं वनम् इत्यादौ धकारस्य अकारस्य वकारस्य इत्येवं रूपेण प्रतिवर्णस्य प्रातिपदिकसंज्ञा यथा न स्यात् तथा अर्थवत् इति पदं दत्तम्। सत्यां प्रातिपदिकसंज्ञायां स्वादयः स्युः ननु संख्याकर्मादेः अभावात् कथं स्वादयः इति चेत् एकवचनम् उत्सर्गतः करिष्यति इति भाष्यकृतोक्तत्वात् अत्र स्वादिप्रत्ययः स्यात्। अतः तद् यथा न भवत् स्यात् तदर्थम् अर्थवत् इति ग्रहणम्। पुनश्च अर्थवत् ग्रहणे नानार्थकस्य इति परिभाषया प्रतिवर्णस्य संज्ञा न भविष्यति इति चेत् अर्थवत् ग्रहणे नानार्थकस्य इति परिभाषायाः अत्र प्रसक्तिः नास्ति। कुतः इति चेत् तस्याः परिभाषायाः प्रयोजकत्वं विशिष्टरूपोपादानत्वे एव प्रवृत्तिः। यथा भ्रश्च भ्रश्च इत्यादौ सूत्रे रेफोत्तर अकारोत्तर जत्व इति अनुपूर्वी तदवच्छिन्न राज इति तद्विषयता राज इत्यत्र तत्प्रयोजकं राज पदम् अतः राजपदेन भ्राज इत्यस्य ग्रहणं भवति न तु प्रातिपदिक नाम भ्राज इत्यस्य ग्रहणं न भवति। राज इति पदेन राज इत्यस्य ग्रहणं भवति भ्राज इत्यस्य ग्रहणं न भवति। क्षम्यतां किञ्चित् वैपरीत्येन उक्तम्। अत्र तु प्रातिपदिक इति सामान्यं गृहीतम् अतः प्रातिपदिक इति सामान्यग्रहणात् तस्याः परिभाषायाः नाम अर्थवत् ग्रहणे नानार्थकस्य इति परिभाषायाः प्रवृत्तिः नास्ति। अस्तु वनं धनम् इत्यादौ सुबुत्पत्तिः भवतु सुब्लुकी नास्ति क्षतिः इति चेत् पुनः उच्यते पचति ध्वनति इत्यादौ अपि दोषः स्यात् इति चेत् तत्रापि दोषः नास्ति। अप्रत्ययः अधातुश्च अवयवानां नाम पचति ध्वनति इत्यादौ अवयवानां प्रातिपदिकसंज्ञा न भवति। कुतः न भवति इति चेत् धातुप्रत्ययान्तपदयोः तदवयवपरत्वेन तत्र निषेधः भवति। नाम धातोः अवयवः पुनश्च प्रत्ययावयवः यः भवति तस्यापि प्रातिपदिकसंज्ञा न भवति इत्येवं रूपेण व्याख्यायते चेत् पचति ध्वनति इत्यादौ अपि दोषः नास्ति इति। एवं सति अर्थवत् ग्रहणस्य किं प्रयोजनम् इति चेत् किञ्चित् अभ्युत्पन्नप्रातिपदिकम् एव ग्राह्यं प्रत्युदाहरणत्वेन। धनशब्दस्य अपि यास्करीत्या धिनोतेर्धनम् इति व्युत्पत्तिपक्षे वनाद्युदाहरणं बोध्यम्। किञ्च औत्सर्गिकम् एकवचनं गमकेन विना न भवति इति नव्यानामाशयः तथा यदि स्वीक्रियते चेत् यथा भाष्यकारैः प्रत्युदाहृतं दशडाडिमान षट्पूपाः इत्यादिकं तदेव अत्र अर्थवत् इत्यस्य प्रत्युदाहरणं बोध्यम्। अस्तु अधातुः इति पर्युदास बलेन नाम
धातुभिन्नं धातुसदृशं सादृश्यं च अर्थवत्वेन इति पर्युदासबलेन अर्थवत् लाभः भवति। पुनः अर्थवत् इत्यस्य ग्रहणं किमर्थम् इति चेत् उत्तरार्थम् इति पूर्वमेव उक्तमासीत्। अत्र कश्चन संकते पर्युदासः नार्थवत्वं गमयति। कुतः इति चेत् अनर्थकयोः अपि धातुप्रत्ययोः दर्शनात्, नाम धातुः प्रत्ययश्च अनर्थकोऽपि दृष्टः। कुत्र चेत् अधिपूर्वस्य एव इङः प्रयोगो भवति सर्वथा, नाम इङ् धातोः पूर्वकस्य एव इङ् धातोः प्रयोगः भवति। तत्र विशिष्टस्य अर्थवत्वमस्ति, नाम अधिपूर्वक इङ् धातोः अर्थवत्वमस्ति, सः अर्थवान् न तु केवलः धातुः इति चेत् यदि एवम् उच्यते चेत् अत्र वक्तव्यं यद्यपि अधिपूर्वकस्य इङः एव प्रयोगो भवति तस्यैव अर्थवत्वमस्ति चेदपि क्रियावाचकत्वं विना धातुसंज्ञा भवितुं नैव अर्हति। क्रिया नाम धातुसंज्ञाकरणाय क्रियावाचकत्वं तस्य स्यात्। अतः धातोः अनर्थक्यम् इति वक्तुं नैव शक्यते। यदि तद् आरोपितं क्रियावाचकत्वं नाम धातुसंज्ञाकरणाय क्रियावाचकत्वम् आरोप्यते चेत् सत्यं तावता एव इष्टसिद्धिर्भविष्यति। प्रकृते प्रत्यय विभागः तत्तद् अर्थविभागश्च सर्वः कल्पितः एव। पुनश्च कश्चित् संकते अत्र अर्थ नाम एवमागतम् अर्थवत् अधातुः इति पर्युदासेन अर्थवत् इति लाभः भवति इत्यस्य लाभः भवति। पुनः कश्चित् संकते औषधेश्च विभक्तावप्रथमायाम् इति सूत्रेऽस्मिन् प्रथमा भिन्नं प्रथमा सदृशं सादृश्यं च विभक्तित्वेन इति पर्युदासेनैव विभक्तेः संभवात् व्यर्थं विभक्तौ इति पदं तद्व्यर्थीभूय ज्ञापयति। नैव युक्तमन्यसदृशाधिकरणे तथा ह्यर्थगतिः इत्यस्य अनित्यत्वम्। अतः अत्र तस्याः परिभाषायाः नाम अनित्यत्वज्ञापनं कृतम्। अनित्यत्वज्ञापने सति धातुभिन्नः धातुसदृशः इति परिदासबलेन अर्थवतः लाभः न शक्यते, यतोहि परिभाषायाः अनित्यत्वम् इति चेत् अत्र यद्यपि परिभाषायाः अनित्यत्वं तथापि यदि इष्टस्थलेपि परिभाषा न प्रवर्तते तर्हि तस्याः परिभाषायाः निर्विषयत्वापत्तिः स्यात्। अतः अत्र परिभाषा प्रवर्तते, किञ्च अनित्यत्वज्ञापनस्य कथञ्चित् आवश्यकत्वे अर्थवद्ग्रहणम् एव ज्ञापकत्वं भवतु। का हानिः? यथा तत्र नाम ओषधेश्च विभक्तावप्रथमायाम् इत्यस्मिन् सूत्रे यथा विभक्तौ इति परिभाषायाः अनित्यत्वं ज्ञापयति, तद्वत् अत्र सूत्रे अर्थवद् इत्यनेनैव परिभाषा ज्ञाप्यताम्। अत्र एवम् उच्यते, भवता पूर्वम् उक्तम् अर्थवत् इति नाम उत्तरार्थं। यदि अर्थवद् इति उत्तरार्थं तर्हि कथम् अर्थवद् इत्यनेन परिभाषा ज्ञापितुं शक्यते इति चेत् अत्र एवं वक्तव्यं, यः किञ्चित् त्रपो न्यायेन इकोचि विभक्तौ इति सूत्रे अज्ग्रहणस्य उत्तरार्थम् उक्त्वा भाष्ये उक्तं यः किञ्चित् त्रपो इति, नाम नलुम्ताङ्गस्य इति निषेधस्य नित्यत्वं ज्ञापितं। तद्वत् अत्रापि अर्थवत् इति उत्तरार्थं भवतु, अत्र परिभाषायाः ज्ञापनार्थं वा भवतु इति अर्थवत् इत्यस्य दलप्रयोजनम् अस्ति। इतोपि बहवः विचाराः सन्ति, सामान्येन समापयामि। अधातुः इति किं यदि चेत् हन् धातोः प्रातिपदिकसंज्ञा यथा न स्यात् तथा अधातुः इति पर्युदासः कृतः। यदि हन् धातोः प्रातिपदिकसंज्ञा स्यात् तर्हि सिद्धायां प्रातिपदिकसंज्ञायाम् अपवादत्वात् हन् धातोः तिङि नाम तिपि अहन् इति रूपं भवति। तत्र पूर्वं या कृता प्रातिपदिकसंज्ञा सा तां प्रातिपदिकसंज्ञाम् इदानीम् आश्रित्य नकारलोपापत्तिः। यतोहि हन् इत्यस्य यथोद्देशपक्षे पूर्वं
प्रातिपदिकसंज्ञा कृता तां प्रातिपदिकसंज्ञाम् आश्रित्य इदानीं नकारः अन्ते अस्ति, अतः नकारलोपापत्तिः अस्ति। तन्निवारणाय अधातुः इति ग्रहणं कृतं। ननु कार्यकालपक्षे प्रत्ययान्तत्वेनैव पर्युदासात् प्रातिपदिकसंज्ञाभावेन न लोपो न भवेत् इति न च वाच्यं। किमर्थम् इति चेत् प्रत्ययलक्षणेन प्रत्यान्त इति पर्युदासः न प्रवर्तते। तत्र किं मानमिति चेत् नगि सम्बुद्ध्योः इति निषेधम् एव। नाम नगि सम्बुद्ध्योः इति निषेधेन प्रत्ययलक्षणेन प्रत्यान्तपर्युदासः न प्रवर्तते इति ज्ञाप्यते। इति अधातुः इत्यस्य प्रयोजनं। पुनश्च प्रत्ययः इति पर्युदासः कुतः इति चेत् तत्र प्रत्ययः इति यदि पर्युदासः न क्रियेत तर्हि सात् पदाद्योः इति सूत्रे सात् ग्रहणं व्यर्थं स्यात्। कुतः इति चेत् सात् पदाद्योः इति सूत्रे यदि प्रत्ययस्य पर्युदासः नास्ति चेत् सात् इत्यस्यापि प्रातिपदिकसंज्ञा स्यात्। सत्यां च प्रातिपदिकसंज्ञायां सुवुत्पत्तिः स्यात्। तदा सुवुत्पत्तौ तस्य पदत्वं स्यात्। पुनश्च पदादित्वादेव शकार निषेधः स्यात्। पुनः सात् इति ग्रहणं व्यर्थम्। अतः अत्र प्रत्ययः इत्यस्य पर्युदासः अस्ति। नाम प्रत्ययः इत्यस्य पर्युदासे सात् पदाद्योः इति सूत्रे सात् ग्रहणं मानम्। यदि प्रत्ययः इति पर्युदासः न क्रियते चेत् सुप्सिकोः अपि प्रातिपदिकसंज्ञा स्यात्। नाम प्रत्ययानामेव अपि प्रातिपदिकसंज्ञा स्यात्। ततः अपि पुनः सुवुत्पत्तिः स्यात्। एवमेव यदि प्रत्यान्तपर्युदासः न क्रियते चेत् हरिषु इत्यादौ करोषि इत्यादौ वा नाम समुदायविशिष्टस्य प्रकृतिप्रत्ययोः उभयोः प्रातिपदिकसंज्ञा स्यात्। ततः विशिष्टात् पुनः सुबुत्पत्तिः स्यात् इत्यादि दोषः अस्ति। इत्येतावत् एव उक्त्वा विरम्यते अनेन रामानुजदासेन। सर्वान् आचार्यान् प्रणम्य। धन्यवादाः भवते। इदानीं श्रीमताम् अध्यक्षमहोदयानाम् अवसरः। कृपया ते स्वकीयवाक्प्रसारणेन अस्मात् विशेषतश्च अद्य दत्तस्वकीयवक्तव्यान् प्रवक्त्रीन् आप्लावयन्तु इति श्रीमन्तः अध्यक्षमहोदयाः। नमो नमः। सर्वान् विद्या रसरसिकान् अभिनन्द्य किञ्चित् वक्तव्यं नास्ति। यद् वक्तव्यं तद् वक्तृभिः उक्तं। वयं तु श्रोतृरूपेणैव अत्र आस्मः। अमन्दः आनन्दः अत्र समजनि सर्वैरपि अत्यन्तं सम्यक् व्याख्यातं। महती प्रसन्नता अनुभूता। तत्र विपिनवर्यः स्वतन्त्रः कर्ता इत्यत्र कर्तृलक्षणे परिष्कारान् अत्यन्तं साधुतया निरूपयत्। बहवः धन्यवादाः, शुभकामनाः। एवमेव श्रीमान् ध्रुववर्यः एरनेकासु संयोगपूर्वस्य इति सूत्रं साधुतया व्याख्यत। अतः तेभ्यः अपि धन्यवादान् अर्पयामि। एवमेव सद्यः शिवमूझावर्यः अर्थवदधातुरप्रत्ययः प्रातिपदिकम् इदम् अत्यन्तं महत्त्वपूर्णं सूत्रं। महान् समयः अत्र अपेक्षते, तथापि संक्षिप्य अत्रत्याः विषयाः क्रोडीकृत्य अत्र प्रतिपादिताः इति महान् सन्तोषः। एवमेव सुश्रीवंशिकावर्य वस्तु नेतार्थस्तेषां वस्तुतद्विधा इति तत् वस्तुनः विषये व्याख्यातवती। तस्यै अपि धन्यवादाः, महान् सन्तोषः। एवमेव कार्यक्रमाः समेधिशीरन् शास्त्रेषु च श्रद्धालवः छात्राः विद्वांसश्च अवश्यं प्रेरिताः भवेयुः। तत्र दत्तचेतोभिः सर्वैः अपि भाव्यम् इत्येव अहं पुनरपि विज्ञापयामि। वस्तुतः एतादृशकार्यक्रमकरणेन सर्वानपि एकस्मिन् मञ्चे उपास्थापयत्
अस्माकम् अत्यन्तं प्रियः शास्त्ररसिकः लक्ष्मणवर्यः विशिष्य धन्यवादार्हः सः स्वामी रामानुज संस्कृतकेन्द्रं संस्थाप्य केन्द्रमाध्यमेन एतादृशान् विशिष्टान् कार्यक्रमान् वस्तुतः एतादृशाः एव कार्यक्रमाः भवन्ति। अतः एतादृशः कार्यक्रमः प्रतिदिनं समेधताम् इत्यपि भगवन्तम् हयवदनं प्रार्थये। लक्ष्मणवर्यं च अत्यन्तं साधुतया वृषम् अभिनन्दामि। सर्वानपि अभिनन्द्य एवमेव कार्यक्रमाः प्रवर्तन्ताम् इत्येव पुनरपि विज्ञाप्य, विशिष्य ये श्रोतारः तेपि अत्यन्तं मनोयोगेन अशृण्वन्, अतः तेभ्यः अपि हार्दिकं धन्यवादं वितीर्य विरमामि। नमामि च सर्वान्। प्रणामाः। इदानीं धन्यवादज्ञापनं। धन्यवादाः श्रीमन्तः अध्यक्षमहोदयाः। येषां सान्निध्ये सभेयं सम्पन्नतामलभत् तेषां श्रीमताम् अध्यक्षवर्याणां चरणारविन्दयोः मदीयाः प्रणतिततयः पौनः पुण्येन विलसन्तु इति। अथ च तेभ्यो भृशं धन्यवादाः पुनः पुनः। या काचिदपि त्रुटिः अनुपयुक्तो वा समाचरितः भवद्भ्यः क्षन्तव्याः। तत्र व्यस्ततापूर्णजिमये अस्मै केन्द्राय प्रदत्तस्वकीयामूल्यसमया भूत्वा समाभिमां सम्पन्नाम् अकारयन् तेभ्यः प्रवक्तृभ्यः श्रोतृगणेभ्यश्च पुनः पुनः धन्यवादं विज्ञापयामि। अथ च सूचना वर्तते, अग्रिमा सभा अगस्त मासस्य 23तमे दिनाङ्के 24 अगस्त मासे वर्तते। अत्र विवक्षवः पञ्जीकरणं विधाय वक्तुं प्रभवन्ति। लिङ्क् सूत्रं, पञ्जीकरण लिङ्क् सूत्रं वाट्सप् चैनल अथवा यूट्यूब चैनल, इंस्टाग्राम, फेसबुक सर्वत्र तत्र अन्तर्जालीयवाहिनीषु प्राप्यते, तत्र द्रष्टुं शक्नुवन्ति। इदानीं मङ्गलपाठेन सभामिमां सम्पन्नतां भवेदिति। मङ्गलाशासनपरैर्मदाचार्यपुरोगमैः सर्वैश्च पूर्वैराचार्यैः सत्कृतायास्तु मङ्गलं। श्रीसत्कृतायास्तु मङ्गलं। श्रीमते रामानुजाय नमः। अडियन् दासान् दास लक्ष्मी नमः। विरमामः।